करोतु महोदय। ओम श्री गुरुभ्यो नमः। हरि ओम। ओम गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणान् ब्रह्मणस्पदानुशृण्वन्नोतिभिः सीदसादनम् श्रीमहागणपतये नमः। ओम प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्र्यवत् आनो दिवो बृहतः पर्वतादा सरस्वती यजता गन्तु यज्ञम् हवन् देवी जुजुषाणा घृताची शग्मान्नो वाचमुषति शृणोतु श्रीवाग्देव्यै नमः। वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अस्तु महोदय। धन्यवादः महोदय। दृश्यते वा? आं महोदय दृश्यते। एकवारं पुनः स्मरणं कुर्मः। नामपदस्य गुणाः वयं गतकक्ष्यायां पठितवन्तः। तत्र मुख्यांशाः लिङ्गं, वचनं, विभक्तिः इति। लिङ्गम् इत्युक्ते पुंलिङ्गं, स्त्रीलिङ्गं, नपुंसकलिङ्गं च। वचनम् इत्युक्ते एकवचनं, द्विवचनं, बहुवचनं। तदनन्तरं विभक्तयः, तस्य विषये इदानीं अग्रे दीर्घतया पठामः। क्रियापदम् इत्युक्ते तत्र पुरुषः, प्रथमपुरुषः, मध्यमपुरुषः, उत्तमपुरुषः इति। वचनम् इत्युक्ते एकवचनं, द्विवचनं, बहुवचनम् इति। तदनन्तरं लकारः इत्युक्ते पास्ट टेन्स्, प्रेजेंट टेन्स्, फ्यूचर टेन्स् एतत् सर्वम् अस्ति किल। तस्याः लकारे विभागं कृतवन्तः, पाणिनि महर्षेण कृतं तत्। तत्सर्वम् अग्रे पठामः। विभक्तिः किमर्थम् इत्युक्ते वस्तुनिर्देशः। बालकः, बालिका, फलम् इति पुंलिङ्गं वा, स्त्रीलिङ्गं वा, नपुंसकलिङ्गं वा तत् ज्ञातुं शक्यते। तत्कारणात् विभक्तेः प्रामुख्यम् अस्ति। If you have any doubts, please ask. क्रियया सह सम्बन्धः। रामं पश्यामि, रामाय ददामि, रामात् स्वीकरोमि। तत्र क्रिया किं कार्यं सम्भवति तस्य साकं सम्बन्धं सूचयति विभक्तिः। महोदय, आम्, पश्यामि पश्यति, रामं पश्यति और पश्यामि। अहमपि पश्यामि किल, अहं सुन्दरीं पश्यामि। अन्यपदार्थेन सम्बन्धः। रामस्य पत्नी, सीतायाः पुत्रः, फलस्य वर्णः, एवं। अन्यपदस्य अन्वयः। रामाय नमः, रामायणात् परं, रामेण सह, एवं वदामः किल। रामेण सह लक्ष्मणः अपि वनं गतवान्, रामेण सह सीता अपि गतवती, एवं।
तदनन्तरं विभक्तयः महोदय अन्वयः मीन्स् अन्वयः इत्युक्ते इट् सूट्स् It's what, ma'am? I didn't hear that. It suits. Actually, atra namaha asti kila. When namaha is there, you definitely know it cannot be applied anywhere else. It suits only this Ramaya Chaturthi. Evam. So it has a particular place. Only there it will Derives. suit. Is it Saha derives, asti. Mode? Huh? Is it derives? Derives. Saha asti. Saha ityukte Ramena saha. So atra tritiya, when tritiya is there, this saha is applied. So namaha and atra Ramayanat param asti kila. Etat sarvam anya vibhak anya kutrapi tasya yogam nasti. Evam. तदनन्तरं विभक्तयः कति विधाः? सप्त. प्रथमा विभक्तिः इत्युक्ते कर्ता, कर्तां सूचयति. रामः, सीता, फलम् इत्यादयः. तदनन्तरं सम्बोधना विभक्तिः अस्ति. तदपि प्रथमा विभक्तौ एव तादृशमेव तस्याः अपि प्रयोगः अधिकतया. तत्र हे राम, हे सीते, हे फलम् एवं. हे फलं नास्ति. तदनन्तरं द्वितीया विभक्तिः. तत्र कर्मपदं सूचयति. रामं, सीताम्. अहं रामं पश्यामि, अहं सीतां आह्वयामि, अहं फलं खादामि एवं. तृतीया विभक्तिः. रामेण वालिः हतः. तदनन्तरं चतुर्थी विभक्तिः. रामाय नमः, सीतायै नमः. So in the Tritiya Vibhakti, this is also in Sanskrit also it's called Karan. Karanaka. The same names are there, Karan, Sampradana, Am. Karta, Karma, Karana, Sampradana, Apadana, Sambandha Shishti. Adhikarana. Tami is Adhikarana. Then Panchami Vibhakti Ramat, Sitayah, Phalat. Shashti Vibhakti Ramasya, Sitayah, Phalasya. Evam. Astu idanim, can you all say a sentence from each Vibhakti? Prayatnam kurmah va? Ganesh Mahodaya va? Yeah. Ami Mahodaya nasti iti manye. Right. Ramah vane gacchati. Dvitiya? Mahodaya? Yeah. Mahodaya. Aham phalam khadami. Gayatri is there. Gayatri Mahodaya asti va? Vadatu Mahodaya. Bye. Aham Sakiya Vidyalayam gachami. Sakhya saha. Sakhya saha Vidyalayam gachami. Harsha Mahodaya. Mahila putriyaha
पुत्र्ये कङ्कणं ददामि। महिला महिला अस्ति किल, अतः ददाति। जननी महिला महिला अथवा जननी ददामि इति नास्ति, तत्र अहं ददामि। ददाति ददाति। हिना महोदय। हिना महोदय नास्ति वा? भक्तः मन्दिरात् गृहम् आगच्छति। मन्दिरात् गृहम् आगच्छति। हा, कार्तिक महोदय। अस्तु महोदय। रामः लङ्कायां बाणेन रावणं हन्ति। कल्पना महोदय। बालकः फलं खादति। माधवी महोदय। Did we miss Shashti Vibhakti? Did we miss Shashti Vibhakti? Kartik Mahoday. Kartik Mahoday, which one did you? He did Panchami. षष्ठी करोतु, षष्ठी करोतु। अहं लङ्कायां कृतवान्, षष्ठी करोतु। No, I have a question. You said, Kartik Mahodaya, you said Hanti, right? Hanti, is it not plural? Bahuvachana? No. Hanti. Hanti hatah tat tasya anya prayogah asti mahodaya. Anya prayogaha. हन्ति एव एकवचनं। हन्ति हतः हताः वा? हताः इति नास्ति, एकनिमिषम् अहं वदामि। षष्ठी विभक्तेः प्रयोगं कुर्वन्तु। सीतायाः पुत्री कार्यालयं गच्छति। सीतायाः पुत्री कार्यालयं गच्छति। अस्तु, अग्रिमः निर्मल महोदय। राम वने गच्छति। रामः वने गच्छति। प्रिया महोदय, प्रीति महोदय। द्वितीया विभक्ति सीता जलम् आनयति। सीता जलम् आनयति। हाँ, प्रिया महोदय। अहं चमसेन भोजनं खादति। खादामि। अहं चमसेन भोजनं खादामि। राज महोदय। अहं देवाय पुष्पम् आनयामि। देवाय पुष्पम् आनयामि। सम्यक्। रमेश महोदय। आरक्षकः चोरान् दण्डेन ताडयति। आरक्षकः चोरान् दण्डेन ताडयति। सुन्दरी महोदय। अहं रामात् वरं स्वीकरोमि। सम्यक्। Thank you. अस्तु, अग्रे महोदय। हन् धातुः हन्ति हतः घ्नन्ति। घ्नन्ति भविष्यति। घ्नन्ति। But in the homework, the first sentence said Ramaha Ravanam Hananti. Is that correct? No. Hanti eva. Hananti typo tankana doshah bhavitum shakyate. Hanti, okay. Hanti eva. Hanti hatah घ्नन्ति। हन्ति हतः घ्नन्ति। हन्ति एकवचनं, हतः द्विवचनं,
बहुवचनं घ्नन्ति घ्नन्ति घ क ख ग घ अस्ति किल त घ्न घ न घ्नन्ति. The homework it is given as hanti only. It is not hananti. Oh, is it? I Yes, read it as hananti. Kindly check it out. It's Okay. given as anti only. Anti, okay. अस्तु. अन्ति हतः हथ हाँ योगेश महोदय अस्ति वा? एषः बालकस्य कन्दुकम् अस्ति. हाँ एषः बालकस्य कन्दुकम् अस्ति. हाँ इदानीम् अत्र एकवचनं बहुवचनं दत्तमस्ति. तस्य उपयोगं कुर्मः वा? अस्तु गणेश महोदय. गणेश महोदय अस्ति वा? नास्ति वा? गायत्री महोदय. किं करोमि? एकवचने एकं वाक्यं, बहुवचने एकं वाक्यं. फर्स्ट प्रथम विभक्ति. आम क्रमेण गच्छामः. रामः सीताया सह वनं गच्छति. रामः सीतया सह वनं गच्छति. रामाः क्रीडाङ्गणे क्रीडन्ति. सम्यक्. हरप्रसाद महोदय. द्वितीया विभक्तिः अहं सदा रामं भजामि. अहं अहं Raman. Mahoday, it can be any other word also, right? I'm sorry? No, my question was, it can be any Pullinga word, right? Any, yeah. Any Pullinga word you can take. Oh, okay. Aham. Balaka. Aham Vrikshan. Aham Vrikshan. No. Phalam. Phalam Vrikshe. द्वितीया विभक्ति प्रयोगमेव वृक्षान्. अहं वृक्षान् पश्यामि. अहं वृक्षान् पश्यामि. हर्ष महोदय. ओके, तृतीया विभक्ति. बालकः कन्दुकेन ताडयति. बालकाः कन्दुकेः ताडयन्ति. कन्दुकेन, कन्दुकं नपुंसकलिङ्गं किल. अत्र वयं पुल्लिङ्गस्य प्रयोगं कुर्वन्तः सन्ति किल, कुर्वन्तः स्मः. बालकाः कन्दुकेः न ताडयन्ति. अत्र कन्दुकशब्दस्य प्रयोगम् अत्र मास्तु. अत्र पुल्लिङ्गशब्द. पुल्लिङ्गशब्द. दण्डेन. ओके.
बालकः दण्डेन ताडयति बालकाः दण्डेः ताडयन्ति दण्डैः ऐ दण्डैः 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 एवं बालकाः दण्डैः ताडयन्ति हीना महोदय भक्तः अर्चनाय मंदिरं गच्छति भक्ताः अर्चनेभ्यः मंदिराणि गच्छन्ति कार्तिक महोदय रामलक्ष्मणयोः क्षम्यतां रामलक्ष्मणौ वानरैः सह भारतदेशात् सीतायै लङ्कां गतवन्तौ सम्यक् अस्ति वा? सम्यक् अस्ति महोदय अग्रिमं द्विवचनं खलु पुनरेकवारं वदतु महोदय रामलक्ष्मणौ द्विवचनोपयोगं रामः लक्ष्मणः स्तौ तदर्थं रामलक्ष्मणौ वानरैः सह सीतायै भारतदेशात् लङ्कां गतवन्तौ सम्यक् धन्यवाद महोदय कल्पना महोदय पंचमी विभक्ति फलं वृक्षात् पतति फलानि वृक्षेभ्यः पतन्ति सम्यक् माधवी महोदय Actually, I'm going back to okay. Aham adhyapakat jnanam prapnomi. Okay. Aham adhyapakebhyah jnanam prapnomi. Thank you. धन्यवाद. निर्मल महोदय with Sashti, right? Rama Lakshmanasya अनुजय मुझे क्लास लगता हाँ बोलो पूरा चौथा हीना महोदय म्यूट करो म्यूट हीना महोदय राम लक्ष्मणस्य अग्रजः अच्छा એટલે ઓછો ડી है हीना महोदय एक निमिषं हाँ अच्छा स्वान्ति हाँ महोदय वदतु राम लक्ष्मणस्य अग्रजः रामः लक्ष्मणस्य अग्रजः and then राम जनानां देवः जनानां देवः देवः that visargam should come out देवः प्रीति महोदय एक प्रश्नम if there is no dvitiya vibhakti there is no karma in the sentence, right? कर्मपदम् अस्ति चेत् द्वितीया विभक्ति अस्ति चेत् सकर्मकः अकर्मकः तद् इदानीं न पठितवन्तः किल अग्रे पश्यामः धन्यवाद प्रीति महोदय सप्तमी विभक्ति रामे मम प्रीतिम् अस्ति प्रीतिः वा
रामे ओ अस्ति रामे मम प्रीतिः अस्ति वृक्षेषु फलानि सन्ति। प्रिया महोदय। प्रथम विभक्ति आरक्षकः सदा राज्यं रक्षति। आरक्षकाः सदा राज्यं रक्षन्ति। राज महोदय। अस्तु अहं देवं नमामि। अहं देवान् पूजयामि। पूजयामि। रमेश महोदय। अहं हस्तेन खादामि। महिलाः हस्तैः रोटिका पचन्ति। सुंदरी महोदय। जननी बालिकाय दुग्धं आनयति। बालिका स्त्रीलिंगम् अस्ति, अत्र पुल्लिङ्गस्य प्रयोगं करणीयम्। बालकाय बालकाय दुग्धम् आनयति। बालकाः रामाय फलानि आनयन्ति। बहुवचनं। बालकाः न चतुर्थी विभक्ति कृतवती किल एकवचने, तस्य बहुवचनं करोतु। जननी बालकाय जननी बालिकायै जननी बालिकायै न पुल्लिङ्गमेव, अत्र स्त्रीलिङ्गं मास्तु। ओ बालकेभ्यः जननी बालिकेभ्यः दुग्धम् आनयन्ति। जनन्यः आनयन्ति, जननी आनयति। अस्तु योगेश महोदय। वृक्षात् फलं पतति, वृक्षेभ्यः फलानि पतन्ति। वृक्षेभ्यः फलानि पतन्ति। इदानीं द्विवचनप्रयोगं। संस्कृते त्रीणि वचनानि सन्ति। एकं प्रश्नम् अस्ति। रमेश महोदय वाक्यं जननी हस्ते रोटिकाः पचति, हस्ते द्विहस्तः अस्ति। हस्तः तत्र बहुवचनं करणीयं। जनन्यः। जनन्यः। I told महिलाः, not जनन्यः. Okay, sorry. Thank you. Yeah. No, I was just having this doubt. संस्कृते त्रीणि वचनानि सन्ति। एकवचनं, द्विवचनं, बहुवचनं। Applies to all 7 vibhaktis. रामः रामौ, बालकः बालकौ, मण्डूकः मण्डूकौ, मयूरः मयूरौ, चषकः चषकौ, चमसः चमसौ। एवं स्त्रीलिंगे सीता सीते, बालिका बालिके, माला माले, जननी जनन्यौ, नदी नद्यौ, लेखनी लेखन्यौ। नपुंसकलिंगे फलं फले, मंदिरम मंदिरे। लेखन्यो और लेखन्यो। लेखन्यौ लेखन्यौ। हाफ आम् आम्, तत्र टङ्कणदोषः।
पुस्तकं पुस्तके, क्रीडाङ्गणं क्रीडाङ्गणे, स्थलं स्थले, ज्ञानं ज्ञाने। इदानीं तस्य उपयोगं कृत्वा वक्तुं शक्यते वा? आम्। प्रयत्नं कुर्वन्तु। गणेश महोदय। रामः फलं खादति। रामौ फलेन खादति। रामौ फलं खादति तस्य अस्तु इदानीम् एकनिमिषं क्रियापद तस्यापि द्विवचनं दृष्ट्वा तदनन्तरं कुर्मः तदा सरलता भविष्यति। बालकः पठति बालकाः पठन्ति तत् सर्वे जानन्ति किल। एवं छात्रः पठति छात्रौ पठतः, बालकः पिबति बालकौ पिबतः, छात्रा लिखति छात्रे लिखतः। किमर्थं छात्रे इति आगतम् अत्र? स्त्रीलिङ्गम् अतः छात्रा इति स्त्रीलिङ्गमस्ति, तस्य द्विवचनमस्ति छात्रे। बालिका खादति बालिके खादतः, नदी वहति नद्यौ वहतः, फलं पतति फले पततः। इदानीं पठति पठतः पठन्ति, लिखति लिखतः लिखन्ति, खादति खादतः खादन्ति, पिबति पिबतः पिबन्ति, वहति वहतः वहन्ति, पतति पततः पतन्ति। इदानीं वचनत्रयमपि उपयुज्य वाक्यानि प्रयत्नं कुर्मः वा? गणेश महोदय। रामः पुस्तकं पठति। रामौ पुस्तकं पठतः। बहुवचन रामः पुस्तकं पठन्ति। सम्यक्। गायत्री महोदय। पाचकः रोटिकां पचति। पाचकौ रोटिकां पचन्तः। पचतः। पाचकाः रोटिकां पचन्ति। हरप्रसाद महोदय। आम्रफलं वृक्षात् पतति। आम्रफले वृक्षे पततः। वृक्षात् तस्य द्विवचनं किम् अस्ति? वृक्षात् वृक्षाभ्याम। So आम्रफले वृक्षाभ्याम पततः। आम्रफलानि वृक्षेभ्यः पतन्ति। हर्ष महोदय। बालकः भोजनं खादति। बालकौ भोजनं खादतः। बालकाः भोजनं
खादन्ति। सम्यक्। हीना महोदय। रामः वनं गच्छति। राम लक्ष्मणौ वनं गच्छतः और रमा सीते उद्याने क्रीडतः। रमा सीते वीणा च उद्याने क्रीडन्ति। कार्तिक महोदय। कर्मकरः भारं वहति। कर्मकरौ भारं वहतः। कर्मकराः भारान् वहन्ति। कल्पना महोदय। अश्वः नगरे धावति। अश्वौ ग्रामे धावतः। अश्वाः वने धावन्ति। माधवी महोदय। कृष्णदेवरायस्य संस्थाने विदूषकः अस्ति। कृष्णदेवरायस्य संस्थाने विदूषकौ स्तः। कृष्णदेवरायस्य संस्थाने विदूषकाः सन्ति। सम्यक्। निर्मल महोदय। बालकः क्रीडाङ्गणे क्रीडति। बालकौ क्रीडाङ्गणे क्रीडतः। बालकाः क्रीडाङ्गणे क्रीडन्ति। प्रीति महोदय। महिला गीतं गायति। महिले गीतं गायतः। महिलाः गीतं गायन्ति। प्रिया महोदय। Okay. I was about to say the Geetam only. It's okay, it's a different song. अन्य गीतं गायति। अन्य गीतं। Yeah. पाण्डवः वनं गच्छति। पाण्डवौ वने गच्छति। पाण्डवाः वने गच्छन्ति। पाण्डवौ पुनरेकवारं वदतु। ओ गच्छतः। पाण्डवौ वने गच्छतः। पाण्डवाः वने गच्छन्ति। राज महोदय। अस्तु। बालकः फलं खादति। बालकौ फलानि खादतः। बालकाः फलानि खादन्ति। रमेश महोदय। नदी वहति, नद्यौ वहतः, नद्याः वहन्ति। सुंदरी महोदय। बालिका ग्रन्थं पठति। बालिके ग्रन्थं पठतः। बालिकाः ग्रन्थान् पठन्ति। योगेश महोदय। बालकः वने गच्छति। वने गच्छतः। बालकाः वने गच्छन्ति। इदानीं अत्र गणेश महोदय। So this table I have to make a sentence, right? Match. Right. अर्चकः मन्त्रः वदति। मन्त्रः वदति वा?
अर्चकः मन्त्रः गर्जति न न मन्त्रः अत्र अर्चकः कर्तृपदमस्ति। करेक्ट मन्त्रं वदति। Okay, so we have to modify according to the अर्चकः मन्त्रं वदति। गायत्री महोदय। छात्रः विद्यालयं गच्छति। हरप्रसाद महोदय। या व्याघ्रः व्याघ्रः वृक्षात् पतति। वृक्षात् पतति व्याघ्रः वा? व्याघ्रः व्याघ्रः वृक्षात् पतति। व्याघ्र falls from the tree. टाइगर। अस्तु अस्तु। हर्ष महोदय। वैद्यः औषधम् आनयति। हीना महोदय। वानरः वृक्षात् पतति और व्याघ्रः वने गर्जति। अस्तु। कार्तिक महोदय। गायिका गीतं गायति। कल्पना महोदय। अध्यापिका पाठं पाठयति। माधवी महोदय। नदी पर्वत to see that पर्वतात् उद्भवति। महिला माला कर्म पद किमस्ति? मालां महिला मालां गुंफति। जननी पायसं पचति। राज महोदय। पुष्पं। प्रिया महोदय। पुष्पं वृक्षात् पतति। पुष्पं अन्यत् किमपि कर्तुं शक्यते वा? पुष्पं तडागे उद्भवति। अथवा पुष्पं तडागे विकसति। ब्लूम्स विकसति। पुष्पं तडागे विकसति। राज महोदय। If it is kamal, आं महोदय। हरप्रसाद महोदय वदतु। If it is a kamalam, so pushpam tadage udbhavati. उद्भवति सम्यगेव। विकसति इत्यस्ति किल, अतः तस्य उपयोगेन सम्यक् भविष्यति। राज महोदय। लोकयानं काशीं गच्छति। काशीं गच्छति। रमेश महोदय। सस्यं बीजात् उद्भवति। सुंदरी महोदय। सस्यं तदभवत्, अन्यत् स्वीकरोतु। सस्यं बीजात्
उद्भवति, can I say? इदानीं सः उक्तवान् किल रमेश महोदय। सस्यं अन्यत् स्वीकरोतु महोदय। सस्यं बीजात्, no, you have to see this, no? Because बीजं योगेश महोदय। लोकयानं मन्दिरे आगच्छति। मन्दिरे आगच्छति। कोऽपि एतत् न स्वीकृतवन्तः। मित्रं मित्रं वृक्षात् पतति। मित्रं पतति। मित्रं काशीं गच्छति। मित्रं काश्यां गच्छति। काश्यां गच्छति, तदपि साधु। अस्तु, इदानीं विशेषक्रियापदानि। हा महोदय। महोदय, how to say that sasyam kshat बीजात् उद्भवति एव। बीजात् उद्भवति। उद्भवति। Is it correct? आम्, सः उक्तवान् किल, रमेश महोदय तदेव उक्तवान्। ओके। अत्र विशेषक्रियापदानि सन्ति। क्रीणाति, तस्य क्रीणीतः क्रीणन्ति। जानाति, जानीतः जानन्ति। गृह्णाति, गृह्णीतः गृह्णन्ति। चिनोति, चिनुतः चिन्वन्ति। शक्नोति, शक्नुतः शक्नुवन्ति। इदानीं वाक्यं वदन्तु गणेश महोदय। द्विवचने त्रीणि वचनानि। बालकः क्रीडाङ्गणे क्रीणाति। क्रीणाति इत्युक्ते किमर्थम्? Is it sorry? अर्थः कः? He buys. Buys something, no? Okay. बालकः क्रीडाङ्गणे क्रीणाति, सम्यक् एव। People come, no, the vendors, they come sell balloons and all those things. That's okay, but usually we no thank you, you have highlighted because I made a mistake in understanding krinati with krinati. That's why I asked. I wanted to check whether you understood the word or no not. I would have got once someone has highlighted. Thanks. अस्तु, वदतु। So बालकः क्रीडाङ्गणे पुष्पः क्रीणाति। पुष्पं क्रीणाति। बालकौ क्रीडाङ्गणे पुष्पौ क्रीणितः। पुष्पं तस्य द्विवचनं किमस्ति? पुष्पे। पुष्पे. But do we need to do no need. Dvivachan of the? No need. पुष्पं क्रीणीतः। पुष्पं क्रीणीतः। बालकौ क्रीडाङ्गणे पुष्पं क्रीणीतः। Napumsakalinga is Divachanam and Bahuvachanam are the same, Mahoday. Napumsakalinga, Divachana and Bahuvachana are the same. No. पुष्पं पुष्पे पुष्पाणि। पुष्पाणि। फलं फले फलानि। पुस्तकं पुस्तके पुस्तकानि। एवमस्ति किल? बहुवचनं वदतु महोदय। बालकः पुष्पे क्रीडाङ्गणे क्रीणन्ति। धन्यवादः। गायत्री महोदय। नर्तकः तिल्लाना जानाति। नर्तकौ तिल्लाना जानीतः।
नर्तकाः तिल्लाना जानन्ति. Haraprasad. Gृह्णाति. जननी शिशुं गृह्णाति. अध्यापकौ पुस्तके गृह्णीतः. गृह्णन्ति. बालकाः फलानि गृह्णन्ति. हर्ष महोदय. महिला पुष्पं चिनोति. महिले पुष्पं चिनुतः. महिलाः पुष्पं चिन्वन्ति. Hina महोदय. Apology, but can you just help me with the meaning of chinoti? Plucks. To pluck. Plucking. Plucking from a tree. I can speak chinoti only. Okay. अस्तु महोदय वदतु. अहं पुष्पं लतेभ्यः चिनोमि. आवां पुष्पे लतेभ्यः चिनुतः. चिनुवः. चिन्वः वा चिनुवः? चिन्वः. वयं पुष्पाणि चिन्वामः. चिन्मः. अस्तु. ओके. कार्तिक महोदय. He said he'll come back. Okay. कल्पना महोदय. शक्नोति. शक्नोति अर्थः कैन न? कैन. बालकः गीतं पाठं पठत शक्नोति. Is it okay? पठितुं शक्नोति. पठितुं शक्नोति. बालकौ गीतं पाठं पठितुम् एव पठितुं शक्नुतः. पठितुं शक्नुतः. बालकाः गीतं पाठं पठितुं शक्नुवन्ति. तस्य पठितुम् इति सर्वत्र एवं तथा एव प्रयोगः. तस्य भेदः नास्ति. अस्तु. माधवी महोदय. Oh, sorry. I was going to say the Krinati. Okay, no, Karoti. क्रीणाति वक्तुम् इच्छति वा? अस्तु वदतु. करोति करोमि. करोति वदामि. I have to think now. Karoti. Okay. I know I can tell a simple word, but I'm just trying. अस्तु. निर्मल महोदय वदति. तत्समये भवती चिन्तयतु किं वक्तव्यम् इति. निर्मल महोदय. बालकः संस्कृत गृहकार्यं करोति. बालकौ संस्कृत गृहकार्यं कुरुतः. बालकाः संस्कृत गृहकार्यं कुर्वन्ति.
प्रीति महोदय। छात्र पाठं शृणोति, छात्रे पाठं शृणुतः, छात्राः पाठं शृण्वन्ति। रिया महोदय। क्षेत्रपालकः कुञ्चिका ददाति, क्षेत्रपालकौ कुञ्चिका दत्तः, क्षेत्रपालाः कुञ्चिका ददति। कुञ्चिकाम् इति प्रयोक्तव्यं किल। कुञ्चिकां ददाति, कुञ्चिकां ददाति, कुञ्चिके सारी कुञ्चिके, कुञ्चिका कुञ्चिके स्त्रीलिङ्गमस्ति किल, अतः कुञ्चिका कुञ्चिके कुञ्चिकाः। क्षेत्रपालः कुञ्चिका ददाति, कुञ्चिकां ददाति, क्षेत्रपालः कुञ्चिके दत्तः, क्षेत्रपालाः कुञ्चिकाः ददति। राज महोदय। राज महोदय नास्ति वा? रमेश महोदय। धनिकः भिक्षुकाय धनिकः एकनिमिषम्। धनिकः भिक्षुकाय धनं ददाति। धनिकौ भिक्षुकाय धनं दत्तः, धनिकाः भिक्षुकाय धनं ददति। सुंदरी महोदय। राज महोदय अस्ति वा? वदतु। बालकः रोदिति, बालकौ रुदितः, बालकाः रुदन्ति। Can I do karoti? वदतु महोदय। मयूरः वर्षाकाले नृत्यं करोति। मयूरौ, or I can say मयूरे. No. मयूरः मयूरौ। मयूरः वर्षाकाले नृत्यं कुरुतः। मयूराः वर्षाकाले नृत्यं कुर्वन्ति। सुंदरी महोदय। बालकः प्रातःकाले विष्णुसहस्रनामस्तोत्रं शृणोति। बालकौ प्रातःकाले विष्णुसहस्रनामस्तोत्रं शृणुतः। बालकाः प्रातःकाले विष्णुसहस्रनामस्तोत्रं शृण्वन्ति। योगेश महोदय। पुरुषः धनं प्राप्नोति, पुरुषो धनं प्राप्नुतः, पुरुषाः धनं प्राप्नुवन्ति। अस्तु। कार्तिक महोदय अस्ति वा? आं महोदय। वदतु महोदय। शिशुः रोदिति, शिशौ वा शिशवौ वा? शिशुः शिशुवः। शिशवः। अस्तु। शिशुः रोदिति, शिशुः रुदितः। शिशुः इति नास्ति, शिशु। शिशु रोदिति, शिशु रुदितः, शिशवः रुदन्ति। गुरुः गुरु गुरवः। गुरवः। अस्तु। How about ikarant, like kavi? कविः कवि कवयः, रविः रवि रवयः। रवि। Okay, thank you. दीर्घमस्ति। अस्तु। इदानीं संबोधनप्रथमा विभक्तिः तत्र कथं भवति?
रामः इत्यस्ति तस्य राम राम हे राम भो राम एवं सीता तस्याः हे सीते सीते सरस्वती Bo सरस्वत्या means Mahoday. Bo is also the same. आम् सम्बोधनमेव यदि Similar to भवती hey. भवती कार्तिक महोदयं प्रष्टुम् इच्छति किञ्चित् प्रश्नं प्रष्टुम् इच्छति तदा भवती भो कार्तिक एवं वक्तुं शक्यते धन्यवादः सरस्वती सरस्वती हे सरस्वती फलं शब्दः तस्य हे फल एव द्विवचनं बहुवचनं तु प्रथमा विभक्ति तावदेव Bho used only for pullinga एकवचने पुल्लिङ्गे पुल्लिङ्गे भो you can't say bho site. हे सीते सामान्यतः हे इत्येव प्रयोगमस्ति भो अपि वक्तुं शक्यते वदन्ति जनाः अत्र संबोधनं गणेश महोदय रामः मम उद्धार माम् उद्धार रामां संबोधन संबोधन कथं भवति नो आई एम नॉट राम हे राम हे राम मम उद्धार माम् उद्धार भो राम माम् उद्धार हे अपि वक्तुं शक्यते चिन्ता नास्ति गायत्री महोदय हे महोदय महोदयः अत्र आगच्छतु महोदय तत्र विसर्गः न भवति संबोधना तत्र संबोधन समये विसर्गः न भवति महोदय अत्र आगच्छतु हे महोदय नास्ति वा हे अपि वक्तुं शक्यते न अपि चिन्ता नास्ति हे महोदय अत्र आगच्छतु does the word bho indicates more respect एवं नास्ति महोदय I think bho is used for friends, amongst friends. I think I don't know. Okay. Bhojanaka aham adya vidyalayam na gacchami. So you have taken out bho. If you want, you can add. There is no problem. Okay. Harsha Mahoday. महोदय गृहकार्यम् अस्ति वा संबोधना कथं भवति तत्र स्त्रीलिङ्गे महोदये गृहकार्यम् अस्ति वा हीना महोदये अम्बा भोजनं ददातु अम्बे भोजनं ददातु अत्र अम्बा अम्बा अपि वक्तुं शक्यते अम्बा अम्बा हे अम्बा एवमपि हे अम्बा हे अम्बा तथापि वक्तुं अम्बे भोजनम् ओके कार्तिक महोदय somebody needs to mute वदतु महोदय पुत्रीम् उद्दिश्य जनकः अथवा जननी उक्तवती पुत्रे उत्तिष्ठतु पुत्री उत्तिष्ठतु we could have said hey putri उत्तिष्ठतु तत्र दीर्घं न भवति ह्रस्वं भवति पुत्री अस्ति किल अत्र अत्र पश्यन्तु
पुत्री एवं पुत्री. Oh, how come it is Nadi, right? Prathama Vibhakti, Ekvachana is Nadi. So it should be न संबोधने ह्रस्वं भवति. हे नदी. Is it हे नदी? नदी तत्रापि हे नदी ह्रस्वमेव, दीर्घं नास्ति. Okay, got it. कल्पना महोदय. मित्र, हे मित्र, श्वः मम गृहम् आगच्छतु. मित्र, श्वः मम गृहम् आगच्छतु. हे मित्र, भो मित्र सर्वं वक्तुं शक्यते. Okay. इदानीं समयः अस्ति वा? 20 निमेषाः अस्ति. अस्तु, तुमुन् प्रत्ययः कुर्मः वा? इदानीं to do, in order to do something, बालकः क्रीडितुम् इच्छति. There were some doubts in the homework. So shall we ask now or wait till the end? We will do this for 10 minutes, then we will discuss. बालकः क्रीडितुम् इच्छति. छात्रा पठितुं विद्यालयं गच्छति. अहं गातुं न शक्नोमि. भवन्तः संस्कृते वक्तुं जानन्ति खलु? अत्र क्रीडितुं, पठितुं, गातुं, वक्तुम् एतत् सर्वं तुमुन् इति प्रत्ययेन भवन्ति. क्रीडितुं टु प्ले, पठितुं टु स्टडी, गातुं टु सिंग, वक्तुं टु स्पीक. This pratyaya is used with kriya padas, with dhatus. Pathati tasya pathitum iti. Kridati kriditum. Likhati lekhitum. Gayati gatum. Vadati vaktum. Chalati chalitum. Gacchati gantum. Shrunoti श्रोतुं. पश्यति द्रष्टुं. धावति धावितुं. शक्नोति शक्तुं. पाठयति पाठयितुं. What is dvivachanam here? Pathati, kridati, likhati? न तत्र द्विवचनं नास्ति. तत् टाइपो. Okay. तत्र क्रियापदं तस्य तुमुन् प्रत्यय एवं. Okay. Please make. I'll change this. I didn't see actually. अस्तु. ददाति दातुं. No, excuse me, Mahodaya. So if you go to so in the first column, dvivachan is wrong. It is just a kriya pada. In the third column also is just a kriya pada, right? Yes. Okay, so there is no dvivachan here at all. No. No dvivachan. द्विवचनमपि नास्ति, बहुवचनमपि नास्ति. बहुवचनमपि नास्ति. तुमुन् प्रत्यय आगच्छति. तत्र टङ्कणदोषः अभवत्. Okay. तदनन्तरं ददाति दातुं, पिबति पातुं, करोति कर्तुं, नृत्यति नर्तितुं, जानाति ज्ञातुं, स्मरति स्मर्तुं. इदानीं प्रयोगं कुर्मः वा गणेश महोदय? रामं पठति. रामः पठति. रामे पठतु. रामः पठितुम् इच्छति.
रामं पठितुम् इच्छति. रामः पठति, रामः पठितुम् इच्छति. He likes to study. Right. रामः पठति, रामं पठितुम् इच्छति. रामः एव, रामः पठितुम् इच्छति. रामः पठितुम् इच्छति. धन्यवादः. गायत्री महोदय. बालकः कन्दुकं क्रीडति. शिशुः कन्दुकेन क्रीडितुं न जानाति. क्रीडितुं न जानाति. हरप्रसाद. लिखति. पुत्री गणितं लेखितुं so what else is required? No. Ganitam likhati va? Ganitam all right. Lekhanam likhatum. Ichchati. Yeah. Putri lekhanam likhitum. Ichchati. Complete that. If you say lekhitum, it's not complete. Oh, okay. You want to complete this sentence. Yes. Yeah. Putri lekhanam likhitum ichchati. Ichchati. Yeah. This is asamapta kriya, they say, because it is not complete. They want to do something like that. Okay. In order to do something. In order to do something. Okay. Harsha Mahoday. गायकः गीतं गायति. गायकः गीतं गातुम् इच्छति. अहं गीताश्लोकं वदामि. अहं गीताश्लोकं वक्तुं शक्नोमि. कार्तिक महोदय. बालक रमेशः चलितुं उद्यानवनं गतवान्. कल्पना महोदय. गच्छति. महिला पुत्री गृहे गच्छति. पुत्र्याः गृहं. पुत्र्याः गृहे गच्छति. महिला पुत्र्या गृहे गन्तुम् इच्छति. पुत्र्याः गृहं गन्तुम् इच्छति. माधवी महोदय. बालिका गीतं शृणोति. बालिका गीतं श्रोतुं मन्दिरं गच्छति. निर्मल महोदय. अहं चलचित्रं पश्यामि. अहं चलचित्रं द्रष्टुम् इच्छामि. चित्रमन्दिरं गच्छामि अथवा उपविशामि. दूरदर्शनं एवम् अस्तु. प्रीति महोदय. व्याघ्रः धावितुम् इच्छति. प्रिया महोदय. अहं गीतं गातुं न शक्नोमि.
अहं गीतं गातुं प्रयत्नं करोमि प्रयत्नं करोमि करोमि। राज महोदय। अध्यापकः पाठयति। अध्यापकः पाठं पाठयितुं पाठयितुं प्रारम्भं करोति कुर्वन्ति करोति। धन्यवादः। अहं महोदयस्य पाठं श्रोतुं लिखामि। किं वक्तुम् इच्छति महोदय? अहं महोदयस्य पाठं श्रोतुं लिखामि। श्रोतुम् is would like to. I would like to. अहं महोदयस्य पाठं श्रोतुम् इच्छामि। सुन्दरी महोदय। बालकः पुस्तकं ददाति। बालकः पुस्तकं दातुम् इच्छति। योगेश महोदय। बालकः दुग्धं पिबति। बालकः दुग्धं पातुम् इच्छति। प्रयत्नं करोति, न इच्छति। शक्नोति। शक्नोति, पातुं शक्नोति, न शक्नोति। अस्तु, इदानीम् अत्रापि अभ्यासः अस्ति। भवन्तः किञ्चित् एतत् कुर्मः वा न वा? कुर्मः। आम् आम्। गणेश महोदय। गायकः गानम् इच्छति। गायकः गीतम् इच्छति। गातुम् इच्छति। गायत्री महोदय। सा नर्तनं शक्नोति। सा नृत्यं शक्नोति। तत्र तुमुन् प्रत्यय। नर्तितुं शक्नोति। नर्तितुं। सा नर्तितुं शक्नोति। क्रीडकः धावतुम् इच्छति। धावितुम्। ओके, धावितुम्। ओके। हर्ष महोदय। सः समाचारं द्रष्टुं दूरदर्शनं पश्यति। दर्शनम् इट्स् द्रष्टुं। सः समाचारं द्रष्टुं दूरदर्शनं पश्यति। हीना महोदय। द्रष्टुम् only, right? द्रष्टुम्। सा सायंकाले उद्याने चलनम् इच्छति। सा सायंकाले उद्याने चलितुम् इच्छति। कार्तिक महोदय। शिक्षकः संस्कृतं पाठनं विद्यालयं गच्छति। शिक्षकः संस्कृतं
पाठितुं विद्यालयं गच्छति पाठयितुं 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 when he himself reads then patitum पठितुं पाठयितुं Okay. कल्पना महोदय भक्ताः भगवद्गीतां शृणोतु इच्छन्ति श्रोतुं इच्छन्ति भक्ताः भगवद्गीतां श्रोतुम् इच्छन्ति धनिकः भिक्षुकाय धनं दानम् इच्छति धनिकः भिक्षुकाय धनं दादा I forgot that word ददतुम् इच्छति Panitum. दातुं दातुम् दातुं निर्मल महोदय अर्चकः अर्चनं प्रातःकाले उत्तिष्ठति अर्चकः अर्चनुम् अर्चितुं प्रातःकाले उत्तिष्ठति अर्चितुम् अर्चयितुम् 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 शिशुः दुग्धं पातुम् इच्छति बालिका अभ्यासं लेखितुं लेखनीम् आनयति वयं संस्कृते सम्भाषणं कर्तुं शक्नुमः. 8:10 and you are still like I have taken हीना महोदय म्यूट करोतु कृपया इदानीं निर्मल महोदय वदतु किञ्चित् प्रश्नाः सन्ति some sentences where we have to do this vibhakti and all that. So